आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवेर्धिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्धिने न व्याधिशोक दारिद्र्यं सूर्यलोकं स गच्छति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राममगोस्त्यो भगवान् ऋषिः। अगस्त्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चित्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वीरस्य भावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्राह्म च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यापां पतिः। पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्विश्वरेता दिवाकरः। हरिदस्वः सहस्रार्चितिः सप्त सप्तर्मिरीचिमान् सिमिरोन्मदनः शम्भुस्त्वष्टा मार्ताण्डंशुमान्। हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनादस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधिप्लवङ्गमः। आतपी मण्डलीमत्र्यः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्म नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमाय द्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिन्निघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एषश्चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाच्च क्रतवच्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः। फलश्रुतिः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः। कच्चिनावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वां तथागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेज नष्टशोको भवत्तदा। धारयान्मास सुप्रीतो राघव प्रयातात्मनान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष्य हृष्ट्वात्मा युद्धाय समुपागमत्। सर्वयत्नेन महतावदे तस्य धृतो भवत्। अधरविरवधन्निरीक्ष्य रामं मुदितमनाः परमं प्रहुष्यमाणः। निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति श्री वाल्मीकि रामायणान्तर्गत आदित्यहृदयस्तोत्रम्।